श्रीगायत्रीसहस्रनामस्तोत्रम्। कैलासे सुखमासीनं तुषारकरशेखरम् बद्धाञ्जलिनमस्कृत्याभ्यर्च्य पृच्छति पार्वती। पार्वत्युवाच किं विन्यास्तं त्वया देव स्वशरीरे निरन्तरम् कथामेतादृशी कान्तिः कथं तेष्टा समृद्धयः सर्वतत्त्वप्रभुत्वं च कथङ्कारमथाश्रयेत् कृपया ब्रूहि देवेश प्रसन्नोऽसि यदि प्रभो। भगवन् विविधा विद्याः श्रोतुमिच्छामि हे प्रभो। यद्यहं प्रेयसिर्भार्या यद्यहं प्राणवल्लभा। इदानीं श्रोतुमिच्छामि गायत्र्या महिमोज्ज्वलम् नाम्नां सहस्रं देवेश कृपया वक्तुमर्हसि। इति श्रुत्वा वचो देव्याः प्रसन्नः प्रभुरीश्वरः श्रूयतामिति चाभाष्य जगाद जगदम्बिकाम्। ईश्वर उवाच शृणु देवि रहस्यं मे कस्याप्यग्रेण वाचयेत्। गोपितं सर्वतन्त्रेषु सिद्धिदं स्तोत्रमुत्तमम् सर्वसौभाग्यजनकं सर्वसम्पत्तिदायकं सर्ववश्यकरं लोके सर्वप्रत्यूहनाशनम्। सर्वव्याधिमुखस्तम्भी निग्रहानुग्रहक्षमं त्वत्प्रीत्या कथयिष्यामि सुगोप्यमपि दुर्लभम्। सर्वपापक्षयकरं सर्वज्ञानमयं शिवं पारायणानां परमा परब्रह्मस्वरूपिणी परा च परमेशानी परब्रह्मात्मिका मता। सा देवी च वरारोहा चेतसा चिन्तयाम्यहम्। ऐश्वर्यपदनिःश्रेणिः वरवादिस्वरूपिणी गायत्र्या दिव्यसाहस्रं सप्ने चाप्तं मम प्रियम्। ऋषिरस्य समाख्यातो महादेवो महेश्वरः। देवता वेदजननी छन्दः सामादिकीर्तितम्। धर्मार्थकाममोक्षार्थे विनियोग उदाहृतः। सर्वभूतान्तरीं ध्यात्वा पद्मासनगतां शुचिः। ततः सहस्रनामेदं पठितव्यं मुमुक्षुभिः। सर्वकार्यकरं पुण्यं महापातकनाशनम्। अथ ध्यानम्। रक्तश्वेतहिरण्यनीलधवलैर्युक्तां त्रिनेत्रोज्ज्वलां रक्तारक्तनवस्रजं मणिगणैर्युक्तां कुमारीमिमां गायत्रीं कमलासनां करतलौ व्यानब्धकुण्डाम्बुजां पद्माक्षीं च वरस्रजं च दधतीं हंसाधिरूढां भजे। ॐ तत्काररूपा तत्त्वज्ञा तत्पदार्थस्वरूपिणी तपस्वाध्यायनिरता तपस्वस्वी जनसंनुता तत्कीर्तिगुणसम्पन्ना तथ्यवाक्यतपोनिधिः तत्त्वोपदेशसम्बन्धा तपोलोकनिवासिनी तरुणादित्यसङ्काशा तप्तकाञ्चनभूषणा तमोपहारिणी तन्त्री तारिणी ताररूपिणी तलादिभुवनान्तस्था तर्कशास्त्रविधायिनी तन्त्रसारा तन्त्रमाता तन्त्रमार्गप्रदर्शिनी। तत्त्वा तन्त्रविधानज्ञा तन्त्रस्था तन्त्रसाक्षिणी। तदेकध्याननिरता तत्त्वज्ञानप्रबोधिनी। तन्नाममन्त्रसुप्रीता तपस्वी जनसेविता। सकाररूपा सावित्री सर्वरूपा सनातनी। संसारदुःखशमनी सर्वयागफलप्रदा। सकला सत्यसङ्कल्पा सत्या सत्यप्रदायिनी। सन्तोषजननी सारा सत्यलोकनिवासिनी। समुद्रतनयाराध्या सामगानप्रिया सती। समानी सामिधेनी च समस्तसुरसेविता। सर्वसम्पत्तिजननी सद्गुणा सकलेष्टदा। सनकादिमुनिध्येया समानाधिकवर्जिता। साध्या सिद्धा सुधावासा सिद्धिः साध्यप्रदायिनी। सम्यगाराध्यनिलया समुत्तीर्ण सदाशिवा। सर्ववेदान्तनिलया सर्वशास्त्रार्थगोचरा। सहस्रदलपद्मस्था सर्वज्ञा सर्वतोमुखी। समया समयाचारा सदसद्ग्रन्थिभेदिनी। सप्तकोटिमहामन्त्र माता सर्वप्रदायिनी। सगुणा सम्भ्रमा साक्षी सर्वचैतन्यरूपिणी। सत्कीर्तिः सात्विकी साध्वी सच्चिदानन्दरूपिणी। सङ्कल्परूपिणी सन्ध्या सालग्रामनिवासिनी। सर्वोपाधिविनिर्मुक्ता सत्यज्ञानप्रबोधिनी। विकाररूपा विप्रश्रीः विप्राराधनतत्परा। विप्रप्रिया विप्रकल्याणी विप्रवाक्यस्वरूपिणी। विप्रमन्दिरमध्यस्था विप्रवादविनोदिनी। विप्रोपाधिविनिर्भेत्री विप्रहत्या विमोचिनी। विप्रत्राता विप्रगोत्रा विप्रगोत्रविवर्धिनी। विप्रभोजनसन्तुष्टा विष्णुरूपा विनोदिनी। विष्णुमाया विष्णुवन्द्या विष्णुगर्भा विचित्रिणी। वैष्णवी विष्णुभगिनी विष्णुमाया विलासिनी। विकाररहिता विश्वा विज्ञानघनरूपिणी। विबुधा विष्णुसङ्कल्पा विश्वामित्रप्रसादिनी। विष्णुचैतन्यनिलया विष्णुस्था विश्वसाक्षिणी। विवेकिनी वियद्रूपा विजया विश्वमोहिनी। विद्याधरी विधानज्ञा वेदतत्त्वार्थरूपिणी। विरूपाक्षी विराड्रूपा विक्रमा विश्वमङ्गला। विश्वम्भरसमाराध्या विश्वभ्रमणकारिणी। विनायकी विनोदस्था वीरगोष्ठी विवर्धिनी। विवाहरहिता विन्ध्या विन्ध्याचलनिवासिनी। विद्या विद्याकरी वेद्या विद्या विद्यप्रबोधिनी। विमला विभवा वेद्या विश्वस्था विविधोज्ज्वला। वीरमध्यावरारोहा पितन्त्रा विश्वनायिका। वीरहत्या प्रशमनी विनम्रजनपालिनी। वीरधीर्विविधाकारा विरोधिजननाशिनी। तुकाररूपा तुर्यश्री तुलसीवनवासिनी। तुरङ्गी तुरगारूढा तुलादाना फलप्रदा। तुलामाघस्नानतुष्टा तुष्टिपुष्टिप्रदायिनी। तुरङ्गमप्रसन्तुष्टा तुलिता तुल्यमध्यगा। तुङ्गो तुङ्गा तुङ्गकुचा। तुहिनाचलसंस्थिता। तुम्बुरादिस्तुतिप्रीता तुषारशिखरीश्वरी। तुष्टा च तुष्टजननी तुष्टलोकनिवासिनी। तुलाधारा तुलामध्या तुलस्था तुर्यरूपिणी। तुरीयगुणगम्भीरा तुर्यनादस्वरूपिणी। तुर्यविद्या लास्यतुष्टा तुर्यशास्त्रार्थवादिनी। तुरीयशास्त्रतत्त्वज्ञा तूर्यवाद्यविनोदिनी। तुर्यनादान्तनिलया तुर्यानन्दस्वरूपिणी। तुरीयभक्तिजननी तुर्यमार्गप्रदर्शिनी। वकाररूपा वागीशी वरेण्या वरसंविधा। वरा वरिष्ठा वैदेही वेदशास्त्रप्रदर्शिनी। विकल्पशमनी वाणी वाञ्छितार्थफलप्रदा। वयस्था च वयोमध्या वयोवस्था विवर्जिता। वन्दिनी वादिनी वर्या वाग्मयी वीरवन्दिता। वानप्रस्थाश्रमस्था च वनदुर्गा वनालया। वनजाक्षी वनचरी वनिता विश्वमोहिनी। वसिष्ठवामदेवादिवन्द्या वन्द्यस्वरूपिणी। वैद्या वैद्यचिकित्सा च वषट्कारी वसुन्धरा। वसुमाता वसुत्राता वसुजन्मविमोचनी। वसुप्रदा वासुदेवी वासुदेवमनोहरा। वासवार्चितपाद श्रीर्वासवारिविनाशिनी। वागीशी वाग्मनस्थायी वशिनी वनवासभोः। वामदेवी वरारोहा वाद्यघोषणतत्परा। वाचस्पतिसमाराध्या वेदमाता विनोदिनी। रेकाररूपा रेवा च रेवातीरनिवासिनी। राजीवलोचना रामा रागिणी रतिवन्दिता। रमणी रामजप्ता च राज्यपा रजताद्रिगा। राकिनी रेवती रक्षा रुद्रजन्मा रजस्वला। रेणुका रमणी रम्या रतिवृद्धा रतारतिः। रावणानन्दसन्धायी राजश्री राजशेखरी। रणमध्या रथारूढा रविकोटिसमप्रभा। रविमण्डलमध्यस्था रजनी राजीवलोचना। रथाङ्गपाणी रक्षोघ्नी रागिणी रावणार्चिता। रम्भाधिकन्यकाराभ्या राज्यदा राज्यवर्धिनी। रजताभ्रीशशक्तिस्था रम्या राजीवलोचना। रम्यवाणी रमाराध्या राज्यधात्री रथोत्सवा। रेवती च रथोत्साहा राजहृद्रोगहारिणी। रङ्गप्रवृद्धमधुरा रङ्गमण्डपमध्यगा। रञ्जिता राजजननी रम्या राकेन्दुमध्यगा। राविणी रागिणी रञ्ज्या राजराजेश्वरार्चिता। राजन्वती राजनीति रजताचलवासिनी। राघवार्चितपादश्री राघवा राघवप्रिया। रत्ननूपुरमध्याढ्या रत्नदीपनिवासिनी। रत्नप्राकारमध्यस्था रत्नमण्डपमध्यगा। रत्नाभिषेकसन्तुष्टा रत्नाङ्गी रत्नदायिनी। निकाररूपिणी नित्या नित्यतृप्ता निरञ्जना। निद्रात्ययविशेषज्ञा नीलजीमूतसन्निभा। नीवारशूकवत्तन्वी नित्यकल्याणरूपिणी। नित्योत्सवा नित्यपूज्या। नित्यानन्दस्वरूपिणी। निर्विकल्पा निर्गुणस्था निश्चिन्ता निरुपद्रवा। निस्संशया निदीहाजा निर्लोभा नीलमूर्धजा। निखिलागममध्यस्था निखिलागमसंस्थिता। नित्योपाधिविनिर्मुक्ता नित्यकर्मफलप्रदा। नीलग्रीवा निराहारा निरञ्जनवरप्रदा। नवनीतप्रिया नारी नरकार्णवतारिणी। नारायणी निरीहा च निर्मला निर्गुणप्रिया। निश्चिन्ता निगमाचारा निखिलागमवेदिनी। निमेषा निमिषोत्पन्ना निमेषाण्डविधायिनी। नीवातदीपमध्यस्था निर्विघ्ना नीचनाशिनी। नीलवेणी नीलखण्डा निर्विषा निष्कशोभिता। नीलांशुकपरिधाना निन्दघ्नी च निरीश्वरी। निःश्वासोच्छ्वसमध्यस्था नित्ययानविलासिनी। यङ्काररूपा यन्त्रेशी यन्त्री यन्त्रयशस्विनी। यन्त्राराधनसन्तुष्टा यजमानस्वरूपिणी। योगिपूज्या यकारस्था यूपस्तम्भनिवासिनी। यमघ्नी यमकल्पा च यशः कामा यतीश्वरी। यमादियोगनिरता यतिदुःखापहारिणी। यज्ञा यज्ञा यजुर्गेया यज्ञेश्वरा पतिव्रता। यज्ञसूत्रप्रदा यष्ट्री यज्ञकर्मफलप्रदा। यवाङ्कुरप्रिया यन्त्री यवदघ्नी यवार्चिता। यज्ञकर्त्री यज्ञभोक्त्री यज्ञाङ्गी यज्ञवाहिनी। यज्ञसाक्षी यज्ञमुखी यजुषी यज्ञरक्षिणी। भकाररूपा भद्रेशी भद्रकल्याणदायिनी। भक्तप्रिया भक्तसखा भक्ताभीष्टस्वरूपिणी। भगिनी भक्तसुलभा भक्तदा भक्तवत्सला। भक्तचैतन्यनिलया भक्तबन्धविमोचिनी। भक्तस्वरूपिणी भाग्या भक्तारोग्यप्रदायिनी। भक्तमाता भक्तगम्या भक्ताभीष्टप्रदायिनी। भास्करी भैरवी भोग्या भवानी भयनाशिनी। भद्रात्मिका भद्रदायिनी भद्रकाली भयङ्करी। भगनिष्यन्दिनी भूम्नि भवबन्धविमोचिनी। भीमा भवसखा भङ्गी भङ्गुरा भीमदर्शिनी। भल्ली भल्लीधरा भीरु भीरुण्डा भीमपापः। भावज्ञा भोगधात्री च भवग्नी भूतिभूषणा। भूतिदा भूमिदात्री च भूपतित्वप्रदायिनी। भ्रामरी भ्रमरी भारी भवसागरतारिणी। भण्डासुरवधोत्साह भाग्यदा भावनोदिनी। गोकाररूपा गोमाता गुरुपत्नी गुरुप्रिया। गोरोचनप्रिया गौरी गोविन्दगुणवर्धिनी। गोपालचेष्टा सन्तुष्टा गोवर्धनविवर्धिनी। गोविन्दरूपिणी गोप्त्री गोकुलानां विवर्धिनी। गीता गीतप्रिया गेया गोदा गोरूपधारिणी। गोपी गोहत्यशमनी गुणिनी गुणविग्रहा। गोविन्दजननी गोष्ठा गोप्रदा गोकुलोत्सवा। गोचरी गौतमी गंगा गोमुखी गुरुवासिनी। गोपाली गोमया गुम्बा गोष्ठी गोपुरवासिनी। गरुडा गमनश्रेष्ठा। गारुडा गरुडध्वजा। गम्भीरा गण्डकी गुम्बा गरुडध्वजवल्लभा। गगनस्था गयावासा गुणवृत्तिर्गुणोद्भवा। देकाररूपा देवेशी दृग्रूपा देवतार्चिता। देवराजेश्वरार्धाङ्गी दीनदैन्यविमोचिनी। देशकालपरिज्ञाना देशोपद्रवनाशिनी। देवमाता देवमोहा देवदानवमोहिनी। देवेन्द्रार्चितपादश्री देवदेवप्रसादिनी। देशान्तरी देशरूपा देवालयनिवासिनी। देशभ्रमणसन्तुष्टा देशस्वस्थ्यप्रदायिनी। देवयाना देवता च देवसैन्यप्रपालिनी। वकाररूपा वाग्देवी वेदमानसगोचरा। वैकुण्ठदेशिका वेद्या वायुरूपा वरप्रदा। वक्रतुण्डार्चितपदा वक्रतुण्डप्रसादिनी। वैचित्ररूपा वसुधा वसुस्थाना वसुप्रिया। वषट्कारस्वरूपा च वरारोहा वरासना। वैदेहि जननी वेद्या वैदेहि शोकनाशनी। वेदमाता वेदकन्या वेदरूपा विनोदिनी। वेदान्तवादिनी चैव वेदान्तनिलयप्रिया। वेदश्रवा वेदघोषा वेदगीता विनोदिनी। वेदशास्त्रार्थतत्त्वज्ञा वेदमार्गप्रदर्शिनी। वैदिकी कर्मफलदा वेदसागरबाडबा। वेदवन्द्या वेदगुह्या वेदाश्वरथवाहिनी। वेदचक्रा वेदवन्द्या वेदाङ्गी वेदवित्कविः। सद्यकाररूपा सामन्ता सामगानविचक्षणा। साम्राज्ञी सामरूपा च सदानन्दप्रदायिनी। सर्वदृक्सन्निविष्टा च सर्वसम्प्रेषिणी सह। सव्यापसव्यदा सव्या सध्रीची च सहायिनी। सकला सागरा सारा सार्वभौमस्वरूपिणी। सन्तोषजननी सेव्या सर्वेशी सर्वरञ्जनी। सरस्वती समाराध्या सामदा सिन्धुसेविता। सन्मोहिनी सदामोहा सर्वमाङ्गल्यदायिनी। समस्तभुवनेशानी सर्वकामफलप्रदा। सर्वसिद्धिप्रदा साध्वी सर्वज्ञानप्रदायिनी। सर्वदारिद्र्यशमनी सर्वदुःखविमोचनी। सर्वरोगप्रशमनी सर्वपापविमोचनी। समदृष्टिः समागुणा सर्वगोप्त्री सहायिनी। सामर्थ्यवाहिनी साङ्ख्या सान्द्रानन्दपयोधरा। सङ्कीर्णमन्दिरस्थाना साकेतकुलपालिनी। संहारिणी सुधारूपा साकेतपुरवासिनी। सम्बोधिनी समस्थेशी सत्यज्ञानस्वरूपिणी। सम्पत्करी समानाङ्गी सर्वभावसुसंस्थिता। सन्ध्यावन्दनसुप्रीता सन्मार्गकुलपालिनी। सञ्जीविनी सर्वमेधा सभा साधुसुपूजिता। समिब्धा सामिधेनी च सामान्यसामवेदिनी। समुत्तीर्णसदाचारा संहारा सर्वपावनी। सर्पिणी सर्पमाता च सावधानसुखप्रदा। सर्वरोगप्रशमनी सर्वज्ञत्वफलप्रदा। सङ्क्रमा समदा सिन्धुः सर्गादिकारणक्षमा। सङ्कटा सङ्कटहरा सकुङ्कुमविलेपना। सुमुखा सुमुखप्रीता समानाधिकवर्जिता। संस्तुता स्तुतिसुप्रीता सत्यवादी सदा स्वदा। धीकाररूपा धीमाता धीरा धीरप्रसादिनी। धीरोत्तमा धीरधीरा धीरस्था धीरशेखरा। धृतिरूपा धनाढ्या च धनपा धनदायिनी। धीरूपा धीरवन्ध्या च धीप्रभा धीरमानसा। धीगेया धीपदस्था च धीशाना धीःप्रसादिनी। मकाररूपा मैत्रेया महामङ्गलदेवता। मनोवैकल्यशमनी मलयाचलवासिनी। मलयध्वजराजश्री माया मोहविभेदिनी। महादेवी महारूपा महाभैरवपूजिता। मनुप्रीता मन्त्रमूर्ति मन्त्रवश्या महेश्वरी। मत्तमातङ्गगमना मधुरा मेरुमण्टपा। महागुप्ता महाभूता महाभयविनाशिनी। महाशौर्य मन्त्रिणी च महावैरिविनाशिनी। महालक्ष्मीर्महागौरी महिषासुरमर्धिनी। मही च मण्डलस्था च मधुरागमपूजिता। मेधा मेधकरी मेध्या माधवी मधुमर्दिनी। मन्त्रा मन्त्रमयी मान्या माया माधवमन्त्रिणी। माया दूरा च मायावी मायाज्ञामानदायिनी। माया सङ्कल्पजननी माया मायविनोदिनी। माया प्रपञ्चशमनी माया संहाररूपिणी। माया मन्त्रप्रसादा च माया जनविमोहिनी। महापथा महाभोगा महाविघ्नविनाशिनी। महानुभावा मन्त्राढ्या महामङ्गलदेवता। इकाररूपा हृद्या च हितकार्यप्रवर्धिनी। हेयोपाधिविनिर्मुक्ता हीनलोकविनाशिनी। ह्रीङ्कारी ह्रीमती हृद्या ह्रीं देवी ह्रीं स्वभाविनी। ह्रीं मन्दिरा हितकरा हृष्टा च ह्रीं कुलोद्भवा। हितप्रज्ञा हितप्रीता हितकारुण्यवर्धिनी। हिताशनी हितक्रोधा हितकर्मफलप्रदा। हिमा हैमवती हैम्नी हेमाचलनिवासिनी। हिमा गजा हितकरी हितकर्मस्वभाविनी। धीकाररूपा धिषणा धर्मरूपा धनेश्वरी। धनुर्धरा धराधारा धर्मकर्मफलप्रदा। धर्मचारा धर्मसारा धर्ममध्यनिवासिनी। धनुर्विद्या धनुर्वेदा धन्या धूर्तविनाशिनी। धनधान्यधेनुरूपा धनाढ्या धनदायिनी। धनेशी धर्मनिरता धर्मराजप्रसादिनी। धर्मस्वरूपा धर्मेशी धर्मा धर्मविचारिणी। धर्मसूक्ष्मा धर्मगेहा धर्मिष्ठा धर्मगोचरा। योकाररूपा योगेशी योगस्था योगरूपिणी। योगा योगीशवरदा योगमार्गनिवासिनी। योगासनस्था योगेशी योगमाया विलासिनी। योगिनी योगरक्ता च योगाङ्गी योगविग्रहा। योगवासा योगभोग्या योगमार्गप्रदर्शिनी। योकाररूपा योधाढ्या योध्री योभसुतत्परा। योगिनी योगिनी सेव्या योगज्ञानप्रबोधिनी। योगेश्वरप्राणनाथ योगीश्वरहृदि स्थिता। योगा योगक्षेमकर्त्री योगक्षेमविधायिनी। योगराजेश्वराराध्या योगानन्दस्वरूपिणी। नकाररूपा नादेशी नामपारायणप्रिया। नवसिद्धिसमाराध्या नारायणमनोहरी। नारायणी नवाधारा नवब्रह्मार्चिताङ्घ्रिका। नगेन्द्रतनयाराध्या नामरूपविवर्जिता। नरसिंहार्चितपदा नवबन्धविमोचिनी। नवग्रहार्चितपदा नवमी पूजनप्रिया। नैमित्तिकार्थफलदा नन्दितारिविनाशिनी। नवपीठस्थिता नादा नवर्षिगणसेविता। नवसूत्रविधानज्ञा नैमिषारण्यवासिनी। नवचन्दनदिग्धाङ्गी नवकुङ्कुमधारिणी। नववस्त्रपरिधाना नवरत्नविभूषणा। नव्यभस्मविदिग्धाङ्गी नवचन्द्रकलाधरा।